श्री नृसिंह पञ्चामृतस्तोत्रम्। अहोबिलं नारसिंहं गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तौषीत् कमलापतिम्। गोविन्द केशव जनार्दन वासुदेव विश्वेश्व विश्वमधुसूदन विश्वरूप श्रीपद्मनाभ पुरुषोत्तम पुष्कराक्ष नारायणाच्युत नृसिंह नमो नमस्ते। देवाः समस्ताः खलु योगिमुख्याः गन्धर्व विद्याधर किन्नराश्च यत्पादमूलम् सततम् नमन्ति तम् नारसिंहम् शरणम् गतोऽस्मि। वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीम् च लक्ष्मीम् यस्य प्रसादात् सततम् लभन्ते तम् नारसिंहम् शरणम् गतोऽस्मि। ब्रह्मा शिवस्त्वम् पुरुषोत्तमश्च नारायणोऽसौ मरुताम् पतिश्च चन्द्रार्कवाय्वग्निमरुद्गणाश्च त्वमेव तम् त्वाम् सततम् नतोऽस्मि। स्वप्नेऽपि नित्यम् जगताम् त्रयाणाम् स्रष्टा च हन्ता विभुरप्रमेयः त्राता त्वमेकः त्रिविधो विभिन्नः तम् त्वाम् नृसिंहम् सततम् नतोऽस्मि। इति स्तुत्वा रघुश्रेष्ठः पूजयामास तम् विभुम् पुष्पवृष्टिः पपाताशु तस्य देवस्य मूर्धनि साधु साध्विति तम् प्रोचुः देवार्षिगणैः सह। देवा ऊचुः राघवेण कृतम् स्तोत्रम् पञ्चामृतमनुत्तमम् पठन्ति ये द्विजवराः तेषाम् स्वर्गस्तु शाश्वतः।